नमो नमः। अहं डॉक्टर कृष्णचंद्र कवि केंद्रीय संस्कृत विश्वविद्यालयस्य श्री सदाशिव परिसरे पुराण इतिहास विद्याशाखायां संविदागत अध्यापकरूपेण कार्यरतः अस्मि। मदीयः विषयः भवति भारतीय ज्ञानपरम्परायां भक्तिदर्शनम्। भारतीय ज्ञानपरम्परायां जीवस्य विमुक्तये आत्मकल्याणसाधनाय च नैके उपायाः सन्ति प्रदर्शिताः। तेषु भक्तिदर्शनम् अथवा भक्तियोगः अन्यतमः भवति। भक्तियोगमाध्यमेन जीवः आत्मनः चरमोत्कर्षतां प्रतिपादयितुं समर्थः जायते। उक्तं च भगवता श्रीकृष्णेन श्रीमद्भागवत महापुराणे योगास्त्रयो मया प्रोक्ता नृणां श्रेयो विधित्सया ज्ञानं कर्म च भक्तिश्च नोपायो न्यस्ति कुत्रचित्। अस्यार्थः भवति भगवता उक्तं यत् प्रत्येकस्य मनुष्यस्य आत्मकल्याणसाधनाय तेन त्रयो योगाः प्रोक्ताः। तेषु योगेषु भक्तियोगः कश्चन श्रेष्ठतमः योगः वर्तते। अनेन योगेन मनुष्यः सारल्येन एव आत्मकल्याण साधयितुं समर्थः जायते। सम्प्रति अयं यः भक्तिशब्दः तस्य शब्दस्य कः अर्थः का च व्युत्पत्ति तं वयं जानीमः। भजसेवायाम् इति धातुः तिन् प्रत्यये भक्तिशब्दः निष्पद्यते, यस्यार्थः भवति ईश्वरं प्रति सेवा प्रेम निष्ठा समर्पण भाव प्रदर्शनम्। ईश्वराय अस्माकं यः भावः भवति श्रद्धाभावः, स श्रद्धाभावः एव भक्तिः इति भवितुम् अर्हति। अयं शब्दः भक्तिशब्दः स्त्रीलिङ्गे प्रयुज्यते। सम्प्रति भक्तेः किं लक्षणं वयं जानीमः। भक्तिशब्दस्य लक्षणं कुर्वन् देवर्षि नारदः कथयति, सा तु परमप्रेमरूपा। अर्थात् इयं या भगवद्भक्तिः भवति सा भक्ति ईश्वराय परमप्रेमरूपा अस्ति। अत्र प्रेमभावप्रदर्शनमेव मुख्यः इति तेन अभिहितं। पुनश्च कथयति, द्वितीये सूत्रे कथयति अमृतस्वरूपा च। पुनश्च इयं या भगवद्भक्तिः सा भक्तिः सर्वेभ्यः जीवेभ्यः अमृततत्त्वं प्रददाति। अत्र अस्यैव भक्तिशब्दस्य व्युत्पत्तिं कुर्वन् महर्षि शाण्डिल्यः स्वकीय भक्तिसूत्रे कथयति, सा परानुरक्तिरीश्वरे। अर्थात् ईश्वरे परानुरक्तिः परमश्रद्धाभावः एव भक्तिः। पुनश्च रूपगोस्वामीपादः स्वकीय भक्तिरसामृत सिन्धौ कथयति, अन्याभिलषिता शून्यं ज्ञानकर्माद्यनावृतम् आनुकूल्येन कृष्णानुशीलनं भक्तिरुत्तमा। अत्र उत्तमा भक्तेः लक्षणं तेन प्रदर्शितम्। उत्तमा भक्ति का तदा उच्यते अन्याभिलषिता शून्यं। वयं सर्वेपि जनाः भक्तिं कुर्मः, परन्तु तत्र अस्माकं कश्चन हेतुः वर्तते। हेतुं विना न कोऽपि जनः भक्तिं करोति, ईश्वरपूजनं न करोति। परन्तु यः हेतुरहितः सन् विना कारणेन अपि यदि ईश्वरं प्रति भक्तिं करोति सा भक्ति उत्तमा भक्ति इति उच्यते। पुनश्च भक्तिरसायन ग्रन्थे तत्र मधुसूदन सरस्वतीपादेन अभिहितं यत् धृतस्य भगवद्धर्म धारावाहिकतां गता सर्वेशे मनसोवृत्ति भक्तिरित्यभिधीयते। अर्थात अस्माकं यः द्रवीभूत भावः, चेतसः यः द्रवीभूत भावः, स भावः यदा ईश्वरं प्रति गच्छति स भाव एव भक्तिपदवाच्यः भवितुम् अर्हति। पुनश्च सम्प्रति वयं भक्ति इत्यस्य भक्तियोगस्य के भेदाः तं वयं जानीमः। भक्तिः आदौ भक्ति परा गौणी भेदेन द्विविधा भवति। तत्र या परा भक्ति इति उच्यते, एषा भक्ति सनक सनन्दन सनातन सनत्कुमार पुनश्च हनुमान् प्रह्लाद इत्यादिषु विद्यमाना आसीत्। पुनश्च या गौणी भक्ति भवति सा गौणी भक्ति द्विविधा जायते, वैधि रागानुगा भेदेन। तत्र या वैधि भक्ति शासने नैव शास्त्रस्य सा वैधि भक्तिरुच्यते
इति वैधिभक्तेः लक्षणं रूपगोस्वामीपादः प्रतिपादयति। वैधिभक्ति श्रवणकीर्तन स्मरण पादसेवन अर्चन वन्दन दास्य भेदेन नवविधा जायते। पुनश्च जहाँ रागानुगा भक्ति इति उच्यते, सा रागानुगा भक्ति कामानुगा सम्बन्धानुगा भेदेन द्विविधा भवति। तत्र जहाँ रागानुगा तत्र जहाँ कामानुगा भक्ति सा भक्ति ब्रजदेवीषु प्रसिद्धा आसीत्। जहाँ तु सम्बन्धानुगा भक्ति भवति सा देवकी वसुदेव नन्द यशोदा इत्यादिषु विद्यमाना आसीत्। सम्प्रति वयं भक्तेः किं महत्त्वं जानीमः। भक्तेः महत्त्वं प्रतिपादयन्तः शास्त्रकाराः कथयन्ति, कलियुगे ईश्वरप्राप्तये ज्ञानकर्मादीनां साधनानां यथावत् अनुष्ठानम् अतीव कष्टकरम् अस्ति। भक्तियोगस्तु अत्यन्तं सुलभः भवति। अस्मिन् कस्यापि जातेः वर्णस्य आवश्यकता नास्ति, केवलम् ईश्वराय समर्पणभावस्य एव आवश्यकता अस्ति। उक्तं च तन्तु भक्ति प्रिया तस्य सततं प्राणतोऽधिका त्वया हुतस्तु भगवान् जाति नीच गृहेषुपि इति श्रीमद्भागवत महात्म्ये कथितमस्ति। अत्र एवं उक्तमस्ति यत् इयं या भगवद्भक्तिः सा भक्ति तया भक्त्या यदि वयम् ईश्वरं प्रार्थयामः तर्हि ईश्वरः अपि नीचगृहेषु गच्छति। नीचजनं प्रति अपि परमभावं श्रद्धाभावं आशीर्वादं च प्रयच्छति। पुनश्च अन्यत्रापि कथितमस्ति, व्याधस्याचरणं ध्रुवस्य च वयो विद्या गजेन्द्रस्य का जाति विदुरस्य जादवपते उग्रस्य किं पौरुषं कुब्जायाः कमनीयरूपमधिकं किं तत्सुदाम्नो धनं भक्त्या तुष्यति केवलं न तु गुणैः भक्तिप्रियो माधव। अर्थात भक्ति निमित्तं एतेषां विषयाणां किमपि कापि आवश्यकता नास्ति। व्याधस्य आचरणं कश्चन व्याधः आसीत्, सोऽपि भक्त्या भगवन्तं प्रार्थितवान्। तस्य प्रार्थनया सन्तुष्टः भगवान् तस्मै वरं दत्तवान् इति। पुनश्च ध्रुवस्य च वयो, तत्र उत्तानपादस्य पुत्रः भवति ध्रुवः। सोऽपि ध्रुवः बाल्यादेव वनं गत्वा तत्र भगवन्तं प्रार्थितवान्। तस्य प्रार्थनया सन्तुष्टः भगवान् तस्मै वरं दत्तवान् इति कथा श्रीमद्भागवते उपलभ्यते। विद्या गजेन्द्रस्य का गजेन्द्रमोक्षप्रसङ्गः श्रीमद्भागवते उपलभ्यते। कदाचित् नक्राक्रान्तः गजः भगवन्तं कमल प्रार्थितवान्। तस्य प्रार्थनया सन्तुष्टः भगवान् आगत्य गरुडपृष्ठे उपवेशनं कृत्वा तत्र आगत्य गजस्य उद्धरणं कृतवान्। पुनश्च का जाति विदुरस्य जादवपते, विदुरः धृतराष्ट्रस्य भ्राता आसीत्। सः जात्या शूद्रः, परन्तु तस्य मनसि या भक्तिभावना आसीत् तया भावनया सन्तुष्टः तस्मै अपि भगवान् श्रीकृष्ण वरं दत्तवान्। पुनश्च उग्रस्य किं पौरुषम्, उग्रसेनः कंसस्य पिता भवति उग्रसेनः। तस्य किमपि पौरुषं नासीत्, किमपि बलं नासीत्, तथापि तस्य मनसि भक्तिभावः आसीत्। तस्य या भक्तिभावना तया भावनया सन्तुष्टः भगवान् तस्मै वरं दत्तवान्, राजपदवीम् अपि प्रदत्तवान्। कुब्जायाः कमनीयरूपमधिकं, कुब्जा कापि एका कुब्जा नारी आसीत्। मथुरागमनकाले सा भगवन्तं श्रीकृष्णचन्द्रं चन्दनादिकम् अभ्यङ्गं प्रदत्तवती। तेन सन्तुष्टः भगवान् श्रीकृष्णः तस्याः सुन्दरत्वं कारितवान्। पुनश्च किं तत् सुदाम्नो धनं, सुदामा इति कश्चन दरिद्रः ब्राह्मणः, स तु भगवतः श्रीकृष्णस्य मित्रमासीत्। तस्य मनसि भक्तिभावः आसीत्। तस्य भक्त्या सन्तुष्टः भगवान् श्रीकृष्णः तस्मै सर्वम् ऐश्वर्यं प्रदत्तवान्। एवं भक्तियोगस्य महन् महत्त्वं विविधेषु शास्त्रेषु प्रतिपादितमस्ति। तदर्थमुच्यते भक्त्या तुष्यति केवलं न तु गुणैः भक्तिप्रियो माधव।
भक्त्या एव भगवान् सन्तुष्टः जायते, न तु गुणैः। अस्माकं बहवः गुणाः भवन्ति, गुणेन ईश्वरः सन्तुष्टः न जायते, केवलं भक्त्या एव ईश्वरः सन्तुष्टः भवति। अतः अस्माभिः सदा भक्तेः आचरणं कर्तव्यं। सर्वदा मननं, चिन्तनं, स्मरणं, पादसेवनं सर्वं किमपि भगवतः कृते एव करणीयम् अस्माभिः। एतदेव मदीयः आशयः अत्र वर्तते। सम्प्रति सारांशः उच्यते। भक्ति एतादृशी एका प्रक्रिया वर्तते। एषा जा प्रक्रिया अत्यंत सुलभा, सर्वैः अपि साधनीया। अत्र कस्यापि वस्तुनः कस्यापि विषयस्य आवश्यकता नास्ति, केवलं मनसि एव चिन्तनं मननम् अस्माभिः करणीयं। भक्तियोगः यद्यपि अयं योगपदेन उच्यते, अनेन योगेन ईश्वरप्राप्तिः सर्वसुलभः भवति। अन्येषां शास्त्राणाम् अध्ययनेन कष्टकरं भवति, ज्ञानसाधनेन अपि कष्टकरं जायते, कर्मयोगसाधनेन अपि। साम्प्रतिके कलियुगे मनुष्याः कर्मयोगसाधने असमर्थाः भवन्ति, परन्तु भक्तिः सर्वसुलभः योगः भवति। अतः अस्माभिः सर्वैः जनैः भक्तियोगः साधनीयः। भक्ति नाम भवति आत्मनः द्रवीभूतभावस्य प्रतिपादनम् एव भक्तिः। सर्वदा भक्त्या एव ईश्वरः सन्तुष्टः भवति। भक्तिं विना न कोऽपि जनः ईश्वरप्राप्तये समर्थः जायते। अतः अस्माभिः सर्वैः भक्तियोगः साधनीयः। भक्तियोगस्य महत्त्वविषये अपि अस्माभिः चिन्ता करणीया। अस्तु, धन्यवादः।